हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। आरव दशकं विराट् पुरुषिनि जगदात्मतत्त्वं वसन्ततिलका छन्दस्सु। एवं चतुर्दश जगन्मयतां गतस्या पाताళमीशतव पादतलं वदन्ति पादोस्वदेशमपि देवरसातळन्ते गुल्पद्वयं खलु महातलमद्भुतात्मन् झङ्गे तलातलमधो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षःसचक्रनिलयस्तव चक्रपाणे ग्रीवामहास्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्नैर्न बद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वगन्धा छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलं त्रुहिणस्य गेहं पक्ष्म्यामि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णो दिशोऽस्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नदरोत्तरोश्रौ तारागणाशरदना समनच्छदंश्रा मायाविलासहसितं स्वसितं समीरो जिह्वाजलं वचनमे सकुन्तपङ्क्तिः सिद्धादयः सरगणास्मुकरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनःसुधांसुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवः वसनन्तु सन्ध्ये सेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः प्रदयोर्नखास्ते हस्ताश्रुसैन्धवमुखागमनं तु कालः विप्राधिवर्णभवनं वदनाब्जबाहो चारूरयुग्मचरणं करुणाम्बुदेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरिसमुदयस्तरवश्चरोमा जीयादिदं वपुरनिर्विचनीयमीसा ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान्। श्रीहरये नमः।